भवाय चन्द्रचूडाय निर्गुणाय गुणात्मने कालकालाय रुद्राय नीलग्रीवाय मङ्गलम् वृषारूढाय भीमाय व्याघ्रजन्माम्बराय च पशूनां तुभ्यम् गौरीकान्ताय मङ्गलम् भस्मोद्धूलितदेहाय व्यालयज्ञोपवीतिनि रुद्राक्षमलाभूषाय व्योमकेशाय मङ्गलं सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिनि सच्चिदानन्दरूपाय प्रमथेशाय मङ्गलं मृत्युञ्जयाय साम्बाय सृष्टिस्थित्यन्तकारिणे त्र्यम्बकाय शान्ताय त्रिलोकेशाय मङ्गलं गङ्गाधराय सोमाय नमो हरिहरात्म य त्रिपुरघ्नाय वामदेवाय मङ्गलम् सद्योजाताय शर्वाय भव्यज्ञानप्रदायिने ईशानाय नमस्तुभ्यं पञ्चवक्त्राय मङ्गलम् सदाशिवस्वरूपाय नमस्तत्पुरुषाय च अघोराय च घोराय महादेवाय मङ्गलम् अघोराय च घोराय महादेवाय मङ्गलम् श्रीचामुण्डाप्रेरितेन रचितं मङ्गलास्पदं तस्य भीष्टप्रदं शिम्भोयः पठेल् मङ्गला